आकालतत्त्वमश्रान्तमात्मनामनुपश्यताम् अतृप्यमृतरूपाय वेङ्कटेशाय मङ्गलम् आकालतत्त्वमश्रान्तमात्मनामनुपश्यताम् अतृप्यमृतरूपाय वेङ्कटेशाय मङ्गलम् प्रायः स्वचरणौ पुंसां शरण्यत्वेन पाणिनां कृपया दिशदे श्रीमद्वेङ्कटेशाय मङ्गलम् दयामृततरङ्गिन्यास्तरङ्गैरिव शीतलैः अपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम् श्रद्भूषान्तरहेतीनां सुषमावहमूर्तये श्रद्भूषान्तरहेतीनां सुषमावहमूर्तये सर्वार्तिशमनायास्तु वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामी पुष्करिणीतटे रमया रममानाय वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरजा मातृमुनिमानसवासिने श्री सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाशासनपरै मदाचार्यपुरोगमै सर्वेच्छ पूर्वैराचार्यै सत्कृतायास्तु मङ्गलम्।